अहो मित्राणि, रम्या खलु धरा गुर्जरी, इह विहरन्ति देवगणाः। सह्याद्रिपर्वतमालातः अरावलीपर्वतपर्यन्तं, गिरीशगीर्णार्तः शत्रुञ्जयाद्रिमाला ननु रमणीया। अहो अत्र जायन्ते पर्वतगुहासु सघनकन्दरासु धूमायितः यज्ञयागादयः। तेषां धूम्रधूमेन सुवासिता ननु धरा गुर्जरी। तत्रापि नित्यम् अवलोकनीया नगरी पादलिप्तपुरी। पालितानगरं यत् पादलिप्तपुरम् इति नाम्नापि ख्यातम् एकम् अद्भुतम् अलौकिकमन्दिराणां नगरं वर्तते। अस्य 8,100 फीट् परिमितम् आदिश्वर भगवतः दर्शनं जायमानं वर्तते। चलतु। शतम् इन्द्राणां स्वरूपं शिल्पकलया दर्शितम् अस्ति, यत् सः अद्भुतं कलाकृतेः उदाहरणं वर्तते। इदमपि विशिष्टम् अस्ति यत् ऋषभसप्ताहस्य तृतीयदिवसे 8,100 परिमितम् आदिश्वर भगवतः मूर्तेः स्थापना अभूत्। पालिताना शत्रुञ्जयस्य उपत्यकायां स्थिता आदिश्वर भगवतः मूर्तिः अलौकिकं सौन्दर्यं प्रकटयति। तस्मिन् समये 10,000 दीपयुक्ता मङ्गलारती अभूत्। अद्य अस्य अलौकिकस्य मन्दिरस्य दर्शनं कर्तुं यात्रिकाः आयान्ति एवं च भक्तिभावं प्रकटयन्ति।